शक्तिरनन्ताश्च जीवा यतो निर्गुणादप्रमेयागुनास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं न भजामः यतश्चा विरासि जगत् सर्वमेतत् तथाभ्यास नो विश्वगोविश्वगोप्ता तथेन्द्रादयोदेवसङ्घामनुष्याः सदा तं गणेशं नमामो भजामः यतो वह्नि भानो भवो भूर्जलन् च यतसागराश्चन्द्रमाव्योमवायुः यतस्थावराजङ्गमावृक्षसङ्घा सदा तं गणेशं नामा। यतो धानवा सङ्घ यतश्चरना वारणाश्वापदाश्च यतः पक्षिकीटायतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षु यतः सम्पदो यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं न यतः पुत्रसम्पाद्यतो वाञ्छितार्थो यतो भक्तविघ्नस्तथानेकरूपा यत शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः यतो यतोनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतो नैकधा स्वर्गलोकाहिना सदा तं गणेशं न मामो यतो वेदवाचो विकुण्ठामनोभिः सदा नेति नेति यत्ता कृणन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं न भजामः